अथ 13 सर्गः। ऋष्यमूकात् स धर्मात्मा किष्किन्धाम् लक्ष्मणाग्रजः जगामसः सुग्रीवो वालिविक्रमपालिताम् समुद्यम्य महच्चापम् रामः काञ्चनभूषितम् शरांश्चादित्यसङ्काशान् गृहीत्वा रणसाधकान् अग्रतस्तु ययौ तस्य राघवस्य महात्मनः सुग्रीवः संहतग्रीवो लक्ष्मणश्च महाबलः पृष्ठतो हनुमान् वीरो नलो नीलश्च वीर्यवान् तारश्चैव महातेजा हरियूथपयूथपः ते वीक्षमाणा वृक्षांश्च पुष्पभारावलम्बिनः प्रसन्नाम्बुवहाश्चैव सरितः सागरङ्गमाः कन्दराणि च शैलांश्च निर्दराणि गुहास्तथा शिखराणि च मुख्यानि दरीश्च प्रियदर्शनाः वैदूर्यविमलैस्तोयैः पद्मैश्चाकोशकुड्मलैः शोभितान् सजलान् मार्गे तटाकांश्चावलोकयन् कारण्डैः सारसैर्हंसैर्मञ्जुलैर्जलकुक्कुटैः चक्रवाकैस्तथा चान्यैः शकुनैः प्रतिनादितान् मृदुषष्पाङ्कुराहारान् निर्भयान् वनगोचरान् चरतः सर्वतः पश्यन् स्थलीषु हरिणान् स्थितान् तटाकवैरिणश्चापि शुक्लदन्तविभूषितान् घोरानेकचरान् वन्यान् विरदान् कूलघातिनः मत्तान् गिरितटोत्कृष्टान् पर्वतानिव जङ्गमान् वानरान् विरदप्रख्यान् महीरेणुसमुक्षितान् वने वनचरांश्चान्यान् खेचरांश्च विहङ्गमान् पश्यन्तस्त्वरिता जग्मुः सुग्रीववशवर्तिनः तेषाम् तु गच्छताम् तत्र त्वरितम् रघुनन्दनः द्रुमषण्डवनम् दृष्ट्वा रामः सुग्रीवमब्रवीत् एष मेघ इवाकाशे वृक्षषण्डः प्रकाशते मेघसङ्घातविपुलः पर्यन्तकदलीवृतः किमेतज्ञातुमिच्छामि सखे कौतूहलम् मम कौतूहलापनयनम् कर्तुमिच्छाम्यहम् त्वया तस्य तद्वचनम् श्रुत्वा राघवस्य महात्मनः गच्छन्नेवाच चक्षेथ सुग्रीवस्तन्महद्वनम् एतद्राघवविस्तीर्णमाश्रमम् श्रमनाशनम् उद्यानवनसम्पन्नम् स्वादुमूलफलोदकम् अत्र 7 जना नाम मुनयः संशितव्रताः 7 शीर्षा नियतम् जलशायिनः 7 रात्रे कृताहारा वायुनाचलवासिनः दिवम् वर्षशतैर्याताः 7 सकलेवराः तेषामेतत्प्रभावेण द्रुमप्राकारसंवृतम् आश्रमम् सुदुराधर्षमपि सेन्द्रैः सुरासुरैः पक्षिणो वर्जयन्त्येतत्तथान्येव न चारिणः विशन्ति मोहाद्येऽप्यत्र न निवर्तन्ति ते पुनः विभूषणरवाश्चात्र श्रूयन्ते सकलाक्षराः तूर्यगीतस्वनश्चापि गन्धो दिव्यश्च राघव त्रेताग्नयोऽपि दीप्यन्ते धूमो ह्येष प्रदृश्यते वेष्टयन्निव वृक्षाग्रान् कपोताङ्गारुणो घनः एते वृक्षाः प्रकाशन्ते धूमसंसक्तमस्तकाः मेघजालप्रतिच्छन्ना वैदूर्यगिरयो यथा कुरु प्रणामम् धर्मात्मंस्तेषामुद्दिश्य राघव लक्ष्मणेन सह भ्रात्रा प्रयतः संहताञ्जलिः प्रणमन्ति हि एतेषाम् ऋषीणाम् भावितात्मना न तेषामशुभम् किञ्चित् शरीरे राम विद्यते ततो रामः सह भ्रात्रा लक्ष्मणेन कृताञ्जलिः समुद्दिश्य महात्मानस्तान् ऋषीनभ्यवादयत् अभिवाद्य च धर्मात्मा रामो भ्राता च लक्ष्मणः सुग्रीवो वानराश्चैव जग्मुः संहृष्टमानसाः ते गत्वा दूरमध्वानम् तस्मात् 7 जनाश्रमात् ददृशुस्ताम् दुराधर्षाम् किष्किन्धाम् वालिपालिताम् ततस्तु रामानुज रामवानराः प्रगृह्य शस्त्राण्युदितोऽग्रतेजसः पुरीम् सुरेशात्मज वीर्यपालिताम् वधाय शत्रोः पुनरागतास्त्विह
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 13 सर्गः।